श्रीमन्नारायणीयं दशकं 16। दक्षो विरिञ्चतनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावम्। यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यगतां सलीलम्। अन्वाचरन् उपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममद्यवात्सीः। शक्रोधते समतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं। कामो वसन्तमलयानिलबन्धुशाली कान्ता कटाक्षविशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजां। भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं त्विह जुषध्वमिति ब्रुवाणः। त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमळै किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि च कष्टम् अशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्। कृद्देशमर्दितमकः सुतुकृत्तशीर्षः देवप्रसादितहरादथ लब्धजीवः। त्वत्पूरितक्रतुवर पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।